यत्र संभिन्नतां याति स्वातिरिक्तभिदादतिः संविन्मात्रं परं ब्रह्म तत्स्वमात्रं विजृम्भते। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परम् न निजं निजवद्भात्य अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाह मजोऽस्मि किमतः परम् व्यतिरिक्तं झटं सर्वं स्वप्नवच्च विनश्यति चिज्झटानां तु यो द्रष्टा सोऽच्युतो ज्ञानविग्रहः स एव हि महादेवः स एव हि महाहरिः स एव हि ज्योतिषां ज्योतिः स एव परमेश्वरः स एव हि परं ब्रह्म तद्ब्रह्माहं न संशयः। जीवः शिवः शिवो जीवः स जीवः केवलः शिवः तुषेण बद्धो व्रीहिः स्यात् तुषाभावेन दण्डुलः एवं बद्धस्तथा जीवः कर्मनाशे सदाशिवः पाशभक्तस्तथा जीवः पाशमुक्तः सदाशिवः। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुर्विष्णोश्च हृदयं शिवः यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषी यथान्तरं न भेदा स्युः शिवकेशवयोस्तथा देहो देवालयः प्रोक्तः स जीवः केवलः शिवः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् अभेददर्शनं ज्ञानं ध्यानं निर्विषयं मनः स्नानं मनोमलत्यागः शौचमिन्द्रियनिग्रहः ब्रह्मामृतं बिभेत् भैक्ष्य माचरेत् देहरक्षणे वसेदेकान्तिको भूत्वा चैकान्ते द्वैतवर्जिते इत्येवमाचरेत् धीमान् स एवं मुक्तिमाप्नुयात्। श्रीपरमधाम्ने स्वस्ति चिरायुष्योन्नम इति। विरिञ्जिनारायण शङ्करात्मकं नृसिंहदेवेश तव प्रसादतः अचिन्त्यमव्यक्त्यमनन्तमव्ययम् वेदात्मकं ब्रह्म निजं विजानते तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवीव चक्षुराधतं तद्विप्रासो विभन्यवोज्जागृवांसः समिन्धते विष्णोर्यत्परमं पदम् इत्येतन्निर्वाणानुशासनमिति वेदानुशासनमिति वेदानुशासनमित्युपनिषत्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। इति श्रीस्कन्दोपनिषत् समाप्ता।